हीन स्वाधीन भुवनत्रयः जयत्यविरतो व्याप्त विश्वः कालो विनायकः पौर्णमासी शशधर इव यः प्रस्फुरन्निस्तरङ्गम् चिद्व्योमस्थार स्फारनादं रुचिविसरसत् बिन्दुवक्त्रोर्मिमालम् आद्यस्पन्दस्वरूपी प्रथयति सकृदोङ्कारशुण्डक्रियादृक् दन्त्यास्यूयं हठात् त्वः शमयतु दुरितं शक्तिजन्मा गणेशः दन्त्यास्यूयं हठात् त्वः प्रदहति दुरितं शक्तिजन्मा गणेशः। प्रणम्यन्ते स्वामी चरण। नारायण। अच्छा जी, ये शिवम मुनि जी अस्माभिः श्रीकण्ठभाष्यं यत्पर्यन्तम् अधीतमासीत् शिवार्गमणिदीपिकायाः स्वाध्यायः चलति स्म। इतरानुपपत्त्यधिकरणं समाप्तं। तदनन्तरं तस्य प्रतिपक्षः आसीत् अन्तस्तद्धर्मोपदेशादित्यपि समाप्तम्। जी। अच्छा, इतः अग्रे साधिक 50तमे पृष्ठे स्वामी चरण। एकाधिकपञ्चाशत्तमे पृष्ठे द्विशताधिक 50तमे पृष्ठे तो एको हि रुद्रः न द्वितीयायतस्तुः य इमान् लोकान् ईशत ईशनीभिः एको बहूनां यो विदधाति कामान् इत्यादि एकवचन श्रवणात्। तत्र एकवचनं वर्तते। एकवचनेन किं प्राप्तम्? एक एव रुद्रस्य एकत्वं। यथा कैश्चित् तु ये शिवतुल्यः जायते इति मन्वानाः शिवतुल्यः जायते इति तत्र भवति किं सद्वितीयत्वम्। एकस्तु शिवः साक्षात् अपरः यत् तत्तुल्यं शिवतुल्यः तत्र शिवे सद्वितीयत्वं भविष्यति न वा? प्रणम्यन्ते स्वामी चरण। नारायण नारायण। तो तत्र कः पक्षः? येषां मते यथा केषाञ्चित् मते अस्मदादिषु अपि उपासनासमुच्चयवादिषु जीवन्मुक्तिः न भवति। येभ्यः जीवन्मुक्तिः स्वीक्रियते काश्मीरकेभ्यः। किन्तु पाशुपतमते हिरण्यजीवान् जीवस्य भवतीव नानात्वं जीवान् व्यावृत्य हिरण्यगर्भं व्यावृत्य जगतः कारणत्वं परमेश्वरस्य एव इति स्थाप्यते। तो यस्य जगतः कारणत्वं स तु एक एव भवितव्यः। तत्र भवनादीनां अनेककर्तृत्वादिवत् अत्र अनेककर्तृत्वं न भवति इति पुरा युक्तिभिः अत्र बहु महत्शास्त्रार्थः प्रवृत्तः। तत्र सर्वाधारस्य सर्वगतस्य आदित्यान्तर्वर्तित्वं च सम्भवति इति युक्तं तदुक्तं तत्र न विरोधः। इदानीं अन्तस्तद्धर्मोपदेशात् इति युक्त्या आदित्यमण्डलान्तरवर्ती हिरण्मयः पुरुषः सः किम् कश्चित् देवताविशेषः यद्वा तत्र आदित्य एव देवता यद्वा कश्चित् जीवः वा यद्वा ब्रह्म एव साक्षात् इति मीमांसते स्मास्मदादिभिः। तो तत्र जीव एव इति न तत्र कश्चित् देवता एव किन्तु परमेश्वरः तत्र नास्ति इति उक्तम्। परमेश्वरः ऐतिरेय आरण्यकादौ तैत्तिरीय आरण्यकेऽपि आदित्यमण्डलान्तरवर्तिनः पुरुष एको नैकः कः किं कं तत्सत्यम् इति वचोभिः आदित्यमण्डलान्तरवर्ती पुरुषः परमेश्वरः एव साक्षात् शिव एव इति प्रतिपादितम्। तो परिचिन्न शरीर विशिष्टतया इत्युपपादयति सर्वाधारस्य। अच्छा, अत्र साधकानुग्रहाय हिरण्मयं किमपि रूपं समासाद्य समास्थाय सवित्रमण्डलवर्तित्वम् सवित्रमण्डल सवित्रीमण्डलम् अधिवसति परमेश्वरे। तत् परमेश्वरः केनचित् परमेश्वरस्य इच्छा एव तत्र भवति। शक्त्यादिरूपेण शब्दार्थयोः संधायिनी परमेश्वर इच्छा भवति। परमेश्वरः केनापि नियमयितुं न शक्यते।
परमेश्वर विषये कश्चित् एवं तत्र कर्तुम् अकर्तुं अन्यथा कर्तुम् अपि समर्थः। तो जीव भावम् आसाद्य आत्मनः परमेश्वर भावम् आसाद्य कश्चित् उपास्य उपासना सौकर्याय कश्चित् स्थूलतमं सगुणं सावयवं सावयवं रूपम् आसाद्य तद् आदित्यमण्डलान्तरवर्ती पुरुषः भवति। स एष अन्तरादित्यो पुरुषः हिरण्मयः। श्रुतिरेव भगवती तस्य शरीरसम्बन्धं सर्वपापरहित्यं च तत्र पाप्मभ्यः उदेति इत्यादि वाक्यानामपि शास्त्रार्थ अस्य अर्थः जातः। वयं हि श्रुतिप्रामाण्यशरणा न युक्तिं बहुमन्महे। कः कथयति? श्रीकण्ठाचार्यः साक्षात् पाशुपतपारम्परिकः। तो अत्र बहुभेदः वर्तते। पाशुपतेषु अपि तत्र श्रुतिप्रामाण्यविरोधेन समतं स्थापयितारः भवन्ति। किन्तु अन्यत्र ये श्रुतिप्रामाण्यम् अनाधृत्य केवलं वचांसि यद्वा आप्त इति निर्दुष्टवचनम् आप्तं तत्र येन केनापि आलिकेन नापितेन जाङ्गलिकेन यत् प्रोक्तं तमैव प्रमाणीकुर्वाणाः श्रुतिविरोधः वरं प्रसज्येत। तादृशाः भवन्ति ये साम्प्रतिकाः, ये किं भवति आगमिका मन्यमानाः। श्रुतिरेव भगवती हि अस्य शरीरसम्बन्धं सर्वपापराहित्यं च प्रतिपादयति। ईशावास्य 44तमे अध्यायेऽपि वर्तते। सपर्यगात् इत्यस्मिन् शुक्रमकायमव्रणमस्नाविरगुं शुद्धम् अपापविद्धम्। तत्र पाप्मना उदेति इति केवलं तत्र किं तदुदाहरणं दत्तं। यदा चंद्र इव राहोः ग्रहात् प्रमुक्तः अश्व इव रोमाणि विधूय पाप्मा विधूय अस्मात् लोकात् किं भवति चंद्र इव पापानि विधूय। ये छान्दोग्ये वर्तते सर्वान्ते। अश्वैरोमाणि विधूय चंद्रमा इव पाप्मभ्यः। तो तत्र पाप्मना उदयति, पाप्मना उदयः अर्थात पाप्मना उद्गमनं भवति केवलं गौणरीत्या। स्वतः शुद्धम् अपापविद्धं सन् परमेश्वरः यः परमात्मा ब्रह्म वा तत्र पाप्मना संलिप्तः पुनः तस्मात् ब्रह्मज्ञानेन उपासनया वा पाप्मा नाशयति इति न। पावकोऽपि संबंधात् न शक्तिमतां दाहकः। वयं हि श्रुतिप्रामाण्यशरणा न युक्तिं बहुमन्महे। बहुमन्महे अत्र बहु नाम अत्र बहुकालः युक्ति इत्यस्य न वयं स्वीकुर्मः, किन्तु श्रुत्यनुकूले नैव युक्तिः तत्र प्रमाणीकुर्मः। श्रुतिम् अपेक्ष्य श्रुतिप्रामाण्यम् अपेक्ष्य अनुमानप्रामाण्यं वयं न बहु कुर्मः। तस्य अनुमानं श्रुत्यनुकूलतर्कं वयम् आसादयामः, श्रुतिप्रतिकूलतर्कं वयं न स्वीकुर्मः। यद् श्रुति निरपेक्षतर्कम् अपि वयं न स्वीकुर्मः। पावको अग्निसम्बन्धात् न शक्तिमतां दाहकः यथा कप्यासं पुण्डरीकाक्ष अक्षिणी। पावकोऽपि अस्य शिवार्कमणि दीपिका बहु गभीरा वर्तते। पारमेश्वर शरीर प्रतिक्षेपतर्कस्य श्रुतिविदो विरोधाभासत्वमुक्तं स्वतोऽपि तस्याभासत्वमाह पावक इति। तत्र पावकोऽपि सम्बन्धात् न शक्तिमतां दाहकः। शक्तिविशेषयुक्तान् भूतवशिनोऽपि दहति। शक्ति विशेषयुक्त भूतवशिनोऽपि दहति। एवं दुःखजनकस्वभावमपि शरीरं धर्मिग्राहकमानसिद्ध सर्वशक्तियुक्तस्य परमेश्वरस्य दुःखं न जनयिष्यति। पुरा युक्तिः दत्तं। यदि परमेश्वरादित्यमण्डलान्तरवर्ती हिरण्मयः पुरुषः कश्चित् देवताविशेषः, तो तत्र
यद्यपि शिवः परमेश्वर एव स्वयं आदित्यमण्डलान्तर्गतपुरुषः तर्हि तस्य अवरत्वेन संसारित्वेन तस्य सुखदुःखादिस्पर्शः भविष्यति एव। तत्र अस्य निराकरणं क्रियते यत् मणि इत्यादिभ्यः कश्चित् मणिविशेषं धृत्वा यदि पावकं स्पृशेत् चेत् तस्य तस्य वह्निदाहः न भवति। एकः कश्चित् मन्त्रः आयाति सीता मातुः कश्चित् मन्त्रः शाबरमन्त्रः वर्तते। मया ये शिवमणिजी सन्ति जी जी स्वामीचरण। हिमालये एकः महात्मा मया अवलोकितः। स सीता मातुः कश्चित् मन्त्रं साधितवान्। तस्य मन्त्रप्रभावेण स दहन् ज्वलन् अपि अंगारान् कराभ्यां हस्तेन उत्थापयति। तथैव रक्तवर्णम् अयः पिण्डं ये अङ्गीठी इति पदवाच्यम् अपि तथैव हस्ताभ्याम् उत्थाप्य इतस्ततः नयति स्म। तस्य वह्निदाहः न भवति। मणिना और औषधिना और मंत्रादिना यस्य अग्नेः तत्र पावकोऽपि सम्बन्धात् न शक्तिमतां दाहकः। यद्यपि पावकः पावके दाहकत्वं भवति एव। पावकस्य तु किं स्वभाव एव धर्म एव दाहकत्वम्। अग्नेः दाहकत्वं धर्मः। तथापि शक्तिमतां ये शक्त्यादिभ्यः मंत्र औषधि जन्य मणि जन्य औषधि जन्य औषधि कश्चित् औषधि विशेषम् उपलिप्य ये अंगारेषु केचन क्वचित् देवताभिः आविष्टाः अंगारेषु चलन्ति। तेषां पादयोः न भवति। तो काचित् औषधिविशेषः पादयोः उपलिप्यते अंगारेषु चलन्ति तेषां पादयोर्दाहः न भवति। एवं अग्नेः दाहकत्वशक्तिः अपि अवष्टभ्यते। शक्तिमतां पावकोऽपि सम्बन्धात् न शक्तिमतां दाहकः न हि दाहक स्वभावको स्वभाव इति पावक शक्ति विशेष युक्तान् भूतवशिनोऽपि दहति। एवं दुःखजनक स्वभावम् अपि शरीरं धर्मिग्राहक समानसिद्ध सर्वशक्तियुक्तस्य परमेश्वरस्य दुःखं न जनयिष्यति। परमेश्वरः तत्र शैवागमिकेषु प्रसिद्धं स्वभाव प्रच्छादनपटुः। परमेश्वरः आत्मनः पारमैश्वर्यं भावं प्रच्छाद्य और कश्चित् मायाधस्तनीयं माया प्रमातृत्वं भजते तथापि तद्वत् पंचकृत्यानि करोति। तो पंचकृत्येषु निरतः तथापि तद्वदेव पंचकृत्यानि माया प्रमाता परमेश्वरवत् एव पंचकृत्यानि करोति। कथं करोति? यतो हि परमेश्वर एव माया प्रमातृत्व रूपं बिभर्ति। माया प्रमातृत्वं नाम पृथक् न भवति किमु परमेश्वरात्। चितिरेव किं चैतन्यपदादवरूढः चितिरेव चित्तम्। चैतन्यपदादवरूढः चितिरेव चित्तं भवति। तद्वत् परमेश्वर एव स्वभावं प्रच्छाद्य तस्य तिरस्करणी शक्तिः स्वभावं प्रच्छाद्य और कश्चित् अवरं रूपं स्वीकृत्य वर्ति। तेन स परमेश्वरः तत्र पंचुकादिभ्यः न निबध्यते। परमेश्वरः पाशबद्धः न भवति। किन्तु परमेश्वरः यं माया प्रमातृत्वं शून्य प्रमातृत्व भावं भजते तस्य भवति पंचकृत्येभ्यः तस्य भवति किं तस्य भवति कंचुकादिभ्यः बन्धनम्। एवं दुःखजनक स्वभावम् अपि शरीरं धर्मिग्राह मानसिद्ध सर्वशक्तियुक्तस्य परमेश्वरस्य दुःखं न जनयति। शरीरं दुःखजनकम् एव इति नियमोऽस्ति चेत् तस्य निर्दाहक एव इति नियमस्य एव शक्तिरहितविषये चरितार्थं भवति। तत्र अन्ये शक्ति किमत्र किं उच्यते प्रतिव्याख्या टीकायां शक्तिदरिद्रस्य एवं भवति। एक धनादिविधौ दरिद्रः भवति अपरः भवति शक्तिदरिद्रः। तो शक्तिदरिद्रस्य एव जीवादिवत् सुखित्व दुःखित्व कर्तृत्व भोक्तृत्व संसारित्वं भवति। यतो हि तेन न ज्ञायते। आत्मनः नित्यशुद्ध बुद्ध मुक्त सुप्रकाशात्म शिवस्वरूपम् अविज्ञाय स इतर साधारणवत् एव तस्य दुःखं भवति।
किंतु यह यदि शिव एव तत्तत् नाट्यं करोति जीवादि भावं विहरति पशुभावं विहरति तो तत्र एवं न भवितव्यम् तत्र दुःखं न भवति इति अत्र यदि परमेश्वर एव हिरण्यमण्डलान्तर्गत स्वरूपं हिरण्मयं पुरुषरूपं बिभर्ति तर्हि तस्यापि संसारित्वात् सुख दुःखादि संयोगः नूनं स्यात् इति अत्र निराकृतम्। क्यों जी शोभनम्? जी स्वामी जी। एवं यह वक्तुं शक्यम् तो अत्र यथा इदानीम् उदाहरणम् इति न कश्चित् युक्तिविरोध इति भावः। एवं यह वक्तुं शक्यम् अक्षिद्वित्वम् उपदेश्य गतत्वात् न विवक्षितं ग्रहीकत्ववत् अक्षिद्वित्वम् उद्देश्य गतत्वात् न विवक्षितं ग्रहीकत्ववत् अत्र युक्तिः किं वर्तते अक्षिद्वितयम् अक्षीणि कति सन्ति किन्तु तेन रूपस्य एक एव ग्रहणं भवति एक एव ग्रहणं न स्यात् ग्रहे तद्वत् अक्षिद्वित्वम् उद्देश्य गतत्वात् अत्र उद्देश्यम् अक्षिद्वित्वम् एकगतत्वात् न विवक्षितं ग्रहीकत्ववत् तो तत्र ग्रहीकत्वं न विवक्षितम् तथा च सम्मार्गस्य सर्वग्रहविषयत्ववत् पुण्डरीकसादृश्यस्य अक्षित्रय विषयत्वं भविष्यति को अस्मिन् विग्रहे पारमेश्वरत्वा संभव शंकावकाशः तत्र पुरा शंका उत्थापिता शंका कृता केनचित् यत् तत्र हिरण्मयः पुरुषः तत्र द्विनेत्र एव ये अस्मिन् ध्यानेपि नेत्रत्रयं नास्ति ध्येयः सदा सवितृमण्डलमध्यवर्ती इत्यादिषु तत्रापि अक्षिणी एव द्वे अक्षिणी निरूप्यते तत्र वृक्षस्य पंचवक्त्रं त्रिनेत्रम् इति शिवस्य ध्यानं तत्र नास्ति तो अत्र उच्यते कप्यासं यथा कप्यासं पुण्डरीकमेवम् अक्षिणी कप्यासं पुण्डरीकमेवम् अक्षिणी इत्यत्र इति त्रिलोचनस्य परमेश्वरस्य लोचनद्वयग्रहणं पुण्डरीकसादृश्यद्वयवर्णनार्थं न तृतीयलोचन भावद्यूतनपरं तथा हि त्रिपुत्रं ब्राह्मणम् इति द्वौ पुत्रौ अस्या अग्निकल्पौ इति युक्ते द्विसंख्याग्रहणं न शेषपुत्रनिषेधपरं किन्तु पुत्रद्वयस्य अग्निसादृश्यपरम् तद्वद अत्रापि कुमुदं रश्मिभिः पिबतीति कपिः आदित्यः तेन असितं विकसितं पुण्डरीकम् कपिरादित्यः तेन विकसितं पुण्डरीकं यथा स्फुरति तथा परमेश्वरस्य लोचनद्वयम् तृतीयलोचनं तु मुकुलितस्वभावं विकसितपुण्डरीकसदृशं न भवति मुकुलितपुण्डरीकसदृशम् इति अभिप्रायः असौ यो वसत्पतिनीलग्रीवो विलोहितः उतैनं गोपा अदृशनदृशन् उदाहर्यः सदृष्टो मृडयाति न उतैनं विश्वाभूतानि सदृष्टो मृडयाति न इति तितिरेणां पाठः नीलग्रीवस्य परमेश्वरस्य सर्वभूतप्रत्यक्षात्वावगमात् स्वरुचाहित त्रिनेत्रो रविः इति तस्य त्रिलोचनत्वावगतेश्च आदित्य एव प्रत्यक्षः परमेश्वरः शिवः तत्र कप्यासं पुण्डरीकाक्षम् इति अस्य विषये आख्यायिका वर्तते ये भवता कदाचित् रामचन्द्र शर्मा भागा जानन्ति रामानुजाचार्यस्य भगवतः रामानुजानां गुरवः गुरून् कश्चित् अद्वैताचार्यः पाठयति अध्यापयति स्म ये बात है। तो तत्रापि उपवित उपमेयं भगवतः अक्षिणी कपेः वानरस्य प्रोथ इत्यनेन उपमितम् इति श्रुत्वा स तु
सा अरोदीत्। रुदन्तं तं वीक्ष्य स कक्षातः एव बहिर्निर्गतः। पुनः तेन अस्य एवं विधा वैष्णवेषु अस्य व्याख्या कथं क्रियते कप्यासं पुण्डरीकाक्षम् इत्यस्य। यथा कप्यासं पुण्डरीकमेव अक्षिणी कम जलम पिबती इति कपिः सखि सुख एव सूर्यकिरणैः सूर्यः जलं पिबति कपिः तस्य आसं तत्र तेन विकसितं कमलं तेन सदृशम् अक्षिणी सदृशे अक्षिणी यस्य असौ एवमेव कप्यासम् तस्य आसनानं आसनम् अथवा तेन विकसितं वा इत्येव अर्थः कर्तुं शक्यते ततः कमलसदृशे अक्षिणी इत्येव अर्थः ते कृतम्। तो अत्र त्रिलोचनम् इति अनेन साधितं श्रीकण्ठाचार्येण। तो अक्षिणी द्वे और तृतीया विकसिताः द्वे अक्षिणी विकसिते और तृतीयं लोचनं भवति मुकुलित। सत्यमाचार्य एवं आदित्यमण्डलान्तरवर्ती पुरुषः स एव त्रिनेत्रः भगवान् शिवः। सत्यमाचार्य अच्छा, श्रितोदरात् रश्मेः पावक जातम् सूर्यकरविविकसित पुण्डरीक सादृश्यं यथा तस्य कप्यासम् इत्यादि वाक्यस्य अर्थः इति व्याख्यातव्यम्। तद्विवक्षायां तु कपिर्मर्कटः तस्यासः आस्यति भविष्यति अनेन इति व्युत्पत्त्या पश्चाद्भागः तत्सादृश्यात् तात शब्दद्वयम्। यथा च मर्कट पश्चात् भागवत लोहितं पुण्डरीकं तत्सादृशं तदर्थम् इत्येव व्याख्यातुम् उचितम्। प्रोदगात्रिन्यायेन रूढिपूर्वकलक्षणा संभवे योग अनौचित्यात्। प्रोदगात्रिन्यायेन यः घेषणौ ये प्रोदगात्रिन्यायः कश्चित् भवति य उदगान महतो अर्णवाद विभ्राजमान स्खलित सलित सलिलस्य मध्यात् समावृषभो लोहिताक्षः इति मंत्रे मंडलांतरवर्तिनो लोहिताक्षत्ववर्णन दर्शनेन अत्रापि शुक्यंतर प्रतिपन्नार्थ वर्णन संभवे अर्धांतर वर्णनानौचित्यात् च न चैवं सतिहीनोपमा दोषः उपमितोपमात्वात् महा महानीलशिलारुचः तुरो निवेदितवान् कंसकूपः कंसकृशः कम सकृशः सविष्टरे श्रितोदया द्वे अभिसाय मुख अभिसाय मुच्चकैः अचूचुरत चंद्रमसोभिरामताम् इत्यादि ये अचूचुरत चंद्रमसोभिरामताम् उपमित उपमात्वात् कप्येः पृष्ठभागेन अपि यदि उपमा क्रियते तच्च निर्दुष्टम्। काव्यशास्त्रे दिशा तत् न सावध्यम्। साक्षात् उपमा नास्ति तत्र तत् आसेन सह कमलस्य तदादृशं यत् कमलं तत्सदृशे अक्षिणी अतः उपमित उपमया तत्र दोषो न जायते। दोषो नास्ति इति एतेषां पक्षः शाङ्करमतानुसारिणां पक्षः। अत्र प्रसिद्धप्रयोगः अत्र प्रस्तूयते। महानीलशिलारुचः पुरो निषेदिवान् कंसकृशः सविष्टरे श्रुतोदयाद्रेः अविसायमुच्चकैः अचूचुरच्चन्द्रमसोभिरामताम् इत्यादिषु अक्षादपि हीनोपमायाः दर्शनात् च। ठीक। अत्र एकस्तु लोहिताक्षस्य और लोहिताक्षत्ववर्णन दर्शनेन अत्रापि श्रुत्यंतर प्रतिपन्नार्थ वर्णन संभवे अर्थांतर वर्णन अनौचित्यात् न चैवं सति हीनोपमा दोषः उपमितोपमात्वात्। तत्र हीनोपमा दोषः उत्तमस्य नायकस्य कश्चित् हीनोपमा अत्र दोषः न स्यात् इति
हीनोपमायाश्च दर्शनाच्च तत्र त्वदानन समश्चंद्र इत्यादिवत् कवि समय सिद्धत्वात् त्वदानन समश्चंद्रः हीनोपमा न दोष इति चेत् तर्हि अनादिकवेः परमेश्वरस्य कृतौ इहापि सानदोष इति संतोष्टव्यम्। तो अत्र पुण्डरीकमेवम् अक्षिणी इति यावत्तु भूमितो भूमेय इत्यादिवत् तद्दोषः नास्ति, किन्तु त्रीणि अक्षाणि त्र्यक्षत्वं कथं साधितुं शक्यते तस्य कृते अग्रे युक्तिः दीयते। न दोष इति सम्यक् एवं चात्र केषाञ्चित् वेदपरिहरणीय न्यायविरोधम् अविगणय्य काव्यपरिहरणीय हीनोपमा दोषभयात् कपिशब्दस्य सूर्ये योगश्रयणमारोपित वृश्चिकभयात् आशीविषमुखे निपातनम्। तो अत्र ये पूर्वपक्षे तावदत्र क्रियते। यदि काव्यपरिहरणीय हीनोपमा दोषभयात् कपिशब्दस्य सूर्ये योगाश्रयणम् आरोप्य अत्र ब्राह्मणारण्यकग्रन्थेषु अतीव तत्र यतो हि येषां व्युत्पत्तिः न भवति, किं नाम व्युत्पत्तिको अर्थः तत्र न स्वीक्रियते, किन्तु नैरुक्तिको अर्थः स्वीक्रियते। एवम् आचार्य। तत्र पूर्वपक्षे तन्न न स्वीक्रियते, साधारणतया तु न स्वीक्रियते। तत्र अहल्यायै जारः, अहल्या इति पदस्यापि सूर्य एव अर्थः। अहल्या रात्रिः, अहल्या रात्रि, तो नैरुक्तिको अर्थः अहल्यायाः रात्रिर्न भवति, व्योत्पत्तिको अर्थः तु रात्रिः भवितुं न शक्यते। तो अहल्यायै जारः इत्यादिवत् तत्र आदित्यः जातवेदः जातं विन्दते इति जातवेदः। अन्यथा तु जातवेद इत्यस्य अग्नि इति अर्थः सर्वत्र निघण्टु इत्यादौ अग्निरेव अर्थः भवति देवेन्द्र मिश्रजी जातवेदः इत्यस्य। जातवेद इति पदस्य अग्नि अर्थः क्रियते। एवम् अग्निरेव आचार्य। अग्निरेव जातं विन्दते इति जातवेदः। सः यदब्रवीत् जातं विन्दते इति जातवेदः सदस्य जातवेदस्यत्वम् अभूत् जातवेदस्यत्वम् अभूत्। तो जातवेदसः तत्र वसिष्ठ इत्यादि अंगिरसः, अंगानां रसः अंगिरसः, तत्र अंगिरसः इत्यादीनां व्योत्पत्तिको अर्थः एवं न सिद्ध्यति। तत्र नैरुक्तिको अर्थः श्रुतिवचनात् श्रुतिः अनेन पदेन एवं विधः अर्थं ज्ञापयति इति ब्राह्मणारण्यकेषु तत्र मंत्ररहस्य पक्षे मंत्ररहस्य परे ब्राह्मणारण्यकग्रन्थेषु येषां व्युत्पत्तिः दीयते। तत्रापि कप्यासम् इति कपिः सूर्यः इति अर्थः अत्र अनेन न स्वीकृतः पूर्वपक्षे। हीनोपमा दोषमेकं परिहर्तुं प्रवृत्तानां तेषां ब्रह्मोपासनां कुर्वन्ति ब्रह्महत्यां करोति वदतामिव। अच्छा, ये दोष भयात् कपिशब्दस्य सूर्ये योगाश्रयणम् आरोपी यौगिको अर्थः यदि सूर्ये स्यात् तो सूर्ये कपिशब्दस्य नैरुक्तिको अर्थः भवितव्यः, यौगिको अर्थः तु न भवति, रूढि अर्थः अपि न भवति। वृषा कविः तद् विष्णुसहस्रनाम नामसु अपि वर्तते। वृषा कपिः कपिः इत्यस्य सूर्य इति अर्थः यौगिकः योगाश्रयणम् आरोपित वृश्चिकभयात् तत्र वृश्चिकभयात् और सर्पमुखे निपातनं नामाभूत् इति कृत्वा हीनोपमा दोषमेकं परिहर्तुं प्रवृत्तानां च तेषां ब्रह्मोपासनां कुर्वन्ति ब्रह्महत्यां करोति यदि वदतामिव। अश्लील निगृहीतार्थत्व रूपौ द्वौ दोषौ प्रसज्येयाताम् एकस्तु दोषः भवति किं हीनोपमा दोष, केवलं हीनोपमा दोषमात्रं परिहर्तुं येषां किं भविष्यति अश्लील निगृहीतार्थत्व रूपौ, एक अश्लील रूपत्वं वेदे अश्लीलत्वम्, अद्वितीय निगृहीतार्थत्व रूपौ।
निगृहीतार्थत्वरूपौ द्वौ दोषौ प्रसज्येयातां परमेश्वरलोचनोपमानेन हीनोपमदोषादपि न तदभिव्यक्ति स्थाने भगवति सूर्ये मरकटप्रसिद्धकपिशब्दप्रयोगरूपम् अश्लीलं कष्टतरम्। भगवती सूर्ये मरकट प्रसिद्ध कपिशब्द प्रयोग रूपम अश्लीलम कष्टतरम। साक्षादेव च परमेश्वरे सकल वेद मंत्र स्तूयमान्य इंद्रान इंद्र अनपकर्ष विषयहीनार्थ गायत्री मंत्र सादृश्यम अनुसंधेयम अभ्युपगच्छताम न हीनोपमाय दोषतयोद भावयितुम उचिता। तो ननोमरकोशे पुंडरीकम सिताम्भोजम इत्यनुशिष्टम तत्र कथम कप्यास विशेषणोपनीतम लौहित्यम लौहित्यम अभ्येत अन्येषु अन्वेतु लौहित्यस्य अन्वयः कप्यास विशेषणोपनीतम लौहित्यम कमले कमलस्य विशेषणं कथं स्यात् इति पूर्वपक्ष। सत्यम तदनुशासनम नाभियुक्त न अभियुक्त सम्मतम। अतः यतः यतः शबरस्वामिना नवमाध्याये मौदगम मौदगम चरुम निर्वपेत श्रियै श्रीकामः इति विहितायाम् इष्टौ पुंडरीकाणि बर्हिषि भवन्ति इति स्तरणार्थत्वेन विहितेषु पुंडरीकेषु अतिदेश प्राप्तस्य दर्भैः दर्भैः स्त्रीणीत हरितैः इति मंत्रस्य दर्भपदस्थाने पुंडरीकपदमिव हरितपदस्थाने रक्तपदम् ऊहितव्यम् इति उक्तम्। पार्थसारथिभिः रक्तपदो हविषा हविषोक्तः रक्तपदो हविषा हविषोक्तः वाक्यकारणेन अपि अत्रैव विषयवाक्ये पुंडरीकविशेषणं कप्यासपदं मर्कटजगनपरतया व्याख्यातम्। कपिशब्दस्य यौगिकार्थमादाय तस्य पदस्य अन्येषु अपि केचिषु चिदर्थेषु वाक्यकारेण प्रदर्शितेषु अपि रूढी प्राबल्यश्रुत्यन्तरदृष्टार्थ परव्याख्यान औचित्य न्यायानुसारिभिः तत्त्वविधिभिः इदमेव व्याख्यानं परिगृहीतं न च एतावता अभियुक्त व्यवहार विरोधे। तत्र पुराणे अभियुक्त नाभियुक्त सम्मतम् इति प्रोक्तं। तत्र न च एतावद् अभियुक्त व्यवहार विरोधः क्वचिदायाति। कतिपय काव्य प्रयोग मात्रदर्शिनः कोशकारस्य वचनं स्वार्थ व्यवस्थापने प्रभवति। तो ननु अत्र य एषोऽन्तरादित्ये हिरण्मयः पुरुषः इत्यादिना वर्णितविग्रहे लोचनं सोमे ग्रहवत् न प्राप्तम् अतो रक्तारविन्द सादृश्य विशिष्टलोचन विधिपरम् इति वाक्यम् अवगन्तव्यम्। तथा च विधेयगतस्य द्वित्वस्य विवक्षितत्वात् न द्वित्वविशेषणेन लोचनान्तरस्य तत्र रक्तारविन्दसादृश्यस्य च व्यवच्छेदो लभ्येत इति उभयापि विग्रहस्य पारमेश्वरत्व व्याघातः। तत्त्वत्रेण अनेन एकस्तु यौगिको यत्र कप्यासम् इति सूर्यस्य कपि इति यौगिको अर्थः स्वीकृत्य केवलम् उपमित उपमेय इति दोषस्य व्यावर्तनाय तत्र का एक विविधः तत्र असमंजसः उपतिष्ठतः। द्विप्रकारः असमंजसः तत्र उपतिष्ठतः। तेन वृश्चिकभ्यः सर्वमुखे निपातः मा भूत् इति कृत्वा पूर्वपक्षेण तन्न स्वीकृतम् और उत्तर सिद्धान्तिना तु एवम् उक्तं यत् भवता युक्तिभिः अत्र किं न सिद्ध्यति त्रिनेत्रः परमेश्वरः आदित्यमण्डलान्तर्वर्ती पुरुषः इति न सिद्ध्यति।
एवं से पूर्वपक्षः उत्तरपक्षः सिद्धान्ती इति अनयोः अस्य सूर्यमण्डलान्तर्वर्ती पुरुषः परमेश्वर एव इति इत्यस्य इति श्वः अस्य विचारः श्वः भविष्यति। पौर्णमासी शशधर इव यः प्रस्फुरन् निस्तरङ्गः चिद्व्योमस्फारनाद रुचिविसरलसद्बिन्दुवक्त्रोर्मिमालम् आत्यस्पन्दस्वरूपी प्रथयति सकृदोङ्कारशुण्डक्रियादृक् दन्त्यास्योऽयं हठाद्वः प्रदहतु दुरितं शमयतु दुरितं शक्तिजन्मा गणेशः शमयतु दुरितं शक्तिजन्मा गणेशः। अद्य श्रोतारः न्यूनाः सन्ति। तामसव्यक्ति व्यपनयनाय शिवः स्तुतः तापत्रयोपशमाय कालिका स्तुतिः महाकालिकोपासनायाः उपदेशः शिवाद्वैतलाभाय शिवप्रपत्तिः। संसारदावदवथुं वः शमयतु चिद्गगनचन्द्रिकाबधेः शमयतु संसारदावदवथुं वः। इह ग्रन्थे चिद्गगनचन्द्रिकाबधेः चिद्गगनचन्द्रिकारूपो ग्रन्थ एव अब्धिः। इस चिद्गगनचन्द्रिका ग्रन्थः अब्धिः इति अत्र नास्ति किमपि अतिशयः नापि अतिशयोक्तिः। यतो हि अस्य तात्पर्यं तात्पर्यनिश्चये अशेष आगमशास्त्रं मूलीकृत्य यदि जनाः कश्चित् स्तोत्रादिकं निगुम्फ्य स्तोत्रादिकं प्रणीय तस्य स्तुत्यात्मकं तस्य रूपं यदि सम्पूर्णम् आगमशास्त्रं पर्यालोड्य तदनन्तरं ईदृशी स्तुतिः कश्चित् निर्मातुं शक्नोति। तो तत्र प्रत्यक्षरे प्रतिपदे प्रतिवाक्ये प्रतिश्लोके सम्पूर्णम् आगमशास्त्रं निगृहीतं वर्तते और तत्र ज्ञानेच्छा क्रिया चित्परा वामा ज्येष्ठा रौद्री इत्यादीन क्वचिदस्याः परमं जगाम तत्तु वर्तते वेदेषु महाभाष्ये उदाहरितं वैदिकं मन्त्रं क्वचिदस्याः परमं जगाम यद्वाग्वदन्ति विचेतनानि राष्ट्रीदेवानां निशसादमन्त्रा चतस्र ऊर्जं दुदेः पयांसि क्वचिदस्याः परमं जगाम। तो अपरिमितायाः अनन्तकल्पायाः भगवत्याः कालकर्षिण्याः स्तुतिपरत्वात् यतो हि भगवत्याः वाग्रूपिण्याः परम्पारं कोऽपि प्राप्तुं न शक्नोति अत एव तद्वत् गभीराशयत्वात् यद्वा अतीव गहनायाः कालकर्षिण्याः भगवत्याः सन्दर्भपरत्वात् ग्रन्थस्य तस्य परम्पारं तत्र समुद्रवत् अस्य उपमा वर्तते। अतएव चंद्रिका चिद्गगनचंद्रिका ग्रंथ एव अब्धिरूपः। अब्धिः तस्य व्याजात् कालिदासचंद्र प्रसूतिः। अब्धिः तत्र समुद्रमन्थनादि समये चंद्रमसः उत्पत्तिः समुद्रात् प्रसिद्धं सर्वत्र आगमादिषु। तो तत्र कालिदासः आगमशास्त्र रूप महाबुधिं निर्मथ्य यदा चंद्रमा उत्पद्यते तथैव शेष आगमश भगवत्याः प्रसादात् तत्र भगवत्याः प्रसादं विना आगमशास्त्रे चञ्चुमात्रम् अपि प्रवेष्टुं न शक्नोति कश्चित् जनः। तो भगवत्याः प्रसादात् अगाधम् आगमशास्त्र महाबुधे पर्यालूढनात्
तस्य बन्धनात् ततः कालिदासरूपचन्द्रः उदितः। सत्यम। कालिदास एव चन्द्रः तस्मात् प्रसूतिः प्रसवो यस्या सा आनन्दिनी श्रोत्रलोकस्य इति शेषः। प्रसूतिः आनन्दिनी स्तुतिर्व्याजात्। आनन्दे स्तुतिः स्तुतिं विशिंशसि आनन्दिनी। तो आनन्दमय्याः परत्वात्, आनन्दमय्याः प्रापकत्वात्, आनन्दमय्याः भगवत्याः भगवतीं पर्यवसेयत्वात्, भगवत्यां पर्यवसेयत्वात् आनन्दिनी एव। आनन्दिनी श्रोत्रलोकस्य इति शेषः। स्तुतिः कालिकाया इति शेषः। वह युष्माकं प्रवृत्तिश्रोत्रीणां प्रवक्तृश्रोत्रीणां दावदवथुं संसारवनाग्निसन्तापं। तत्र परमानन्दस्य प्राप्तिः सर्वानर्थनिवृत्तिरूपो मोक्ष एव भगवत्याः पारमार्थिकं स्वरूपं। संसार रूप संसार दावद अवधम संसार तत्र परमानंद रूपस्य आनंदिनी श्रोत्रलोकस्य आनंद रूपत्वात् आनंद प्रापकत्वात् आनंदये आनंदस्य प्रापकत्वात् भवति परमानंद रूपिणी भगवती परमानंद प्राप्ति हेतुभूता भगवती। संसार दावदथुं सर्वानर्थ निवृत्तिः। त्रिविध तापरूप संसारः तस्य अग्निसंतापं शमयतु दुरितापनयेन दूरीकरोतु इति योजना। अत्र दुरितापनयनं भवति। एकः श्लोकः वर्तते शिवमणि शिवमणि सन्ति किं गता वा? जी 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 अस्मि स्वामीचरण। एकः श्लोकः वर्तते ये कालिकालघनपाश नितान्तबद्धा ये चण्डि चण्ड गुरुकलमश सिन्धुमगना जी ये देवी दुर्धर कृतांस मुखांतरस्था तान पासी मोचयस तारयति स्मृतैव। जी हाँ। हाँ, ये लिख्यते कंठस्थं क्रियते अतीव मनोहरं वर्तते। ये देवी दुर्धर कृतांत मुखांतरस्था ये काली काल घनपाश नितांत बद्धा ये चंडी चंड गुरु कलमश सिंधु मगना तान पासी मोचयसी तारयसी स्मृतैव। तो अद्य ये देवी दुर्धर कृतांत मुखांतरस्था दुर्धरताम मुखं मुखांतरस्था ये चंडी चंड गुरु कलमश सिंधु मगना। ये दे किंचित पर्वापर्यम अपि स्वयं मोहनी तत् पाठभेदः वर्तते। जी हे देवी गुरु ये जनाः ये देवी दुर्धर कृतांत मुखांतरस्था जी अभिमान ये महति ये देवी दुर्धर कृतांत मुखांतरस्था ये चंडी चंड गुरु कीविष ये कलमश सिंधु मगना ये काली काल घनपाश नितांत बद्धा तान पासी मोजयसी तारयसी स्मृतैव। तेषां केचन तत्र संसार सिन्धौ निमग्नाः तान् तारयसि। ये संसार निगडेन निबद्धाः दुर्धर कृतान्त मुखान्तरस्था तान् तारयसि मोचयसि और परम्पारं नयसि। तो एवं दिव्याः गोस्त्री गोविंद रूपिणी। एवं गोप्त्री गोविंद रूपिणी वा त्वल्लोचन उपास्य देवतायाः प्राग अनिर्देशेन इदमापरामर्शा योगात्। वस्तुतस्तु अच्छा बुद्धौ सन्निहिता समुपाद अग्रे आगता वयं दुरितापनयेन दूरीकरोतु इति योजना। तत् दुरितापनयनं कृष्णचान्द्रायणादिभिः न क्रियते प्रायश्चित्तान्तरं वृथा। ये दर्शनात् पापशमनि जपात् मृत्युविनाशिनी पूजता दुःख दौर्भाग्यहरा त्रिपुरसुन्दरी। दर्शनमात्रेणैव सर्वेऽपि पाप्मा नश्यन्ति। दर्शनात् पापशमनी जपात् मृत्युविनाशिनी मृत्युविनाशी नाम जन्म मृत्यु परंपरामेव तावत् जपेन नाशयति।
जपाल मृत्यु विनाशिनी पूजिता दुख दौर्भाग्यहरा त्रिपुर सुंदरी। तो एवं भगवत्याः दुरितापनयनेन दूरीकरोतु शमयतु। तत्र प्रशमः दुरितानाम् अपनयनेन ब्रह्मविद्यया कर्तृत्व भोक्तृत्वं नश्यति। स्वभावस प्रकाशात्म परशिवस्य ज्ञापकत्वात् पत्सिभिज्ञापकत्वात् ब्रह्मविद्यामयी भगवती पापानि पुण्यानि च विनाशयति। एवं भवति दुरितानाम् अपनयनम्। दूरीकरोतीति योजना। चित गगन चंद्रस्य प्रकाशके अस्मिन् चंद्रे चंद्रिकात्वम् आरोपयितुं कालिदासे चंद्रत्वारोपः। तो एकस्तु चिदगगन चंद्रिका रूप महाबुधेः आलोडनेन यथा चतुर्दश रत्नानि तत्र समुत्पन्नानि तेषु चंद्रमास उत्पन्नः तेषु चंद्रमा समुत्पन्नः चंद्रः समुत्पन्नः तादृशः कालिदासः महाकविः। अपरः अक्ष्य कालिदासे चंद्रत्वारूपः चिदगगनस्य प्रकाशकत्वम्। चिदगगनं क्व भवति विशुद्धिचक्रे। विशुद्धिचक्रे चिदगगनं भवति। तस्य चकोराणामासीत् अतिरसतया चञ्चुजडिमा। विशुद्धिचक्रे यत् चंद्रमंडलम चतुर्दश षोडश चंद्रमसः कला एव विशुद्धिचक्रस्य षोडश कला भवन्ति। तत्र संयमेन गूढार्थ आगमस्य रहस्यं गूढार्थ रहस्यं योगी अधिगन्तुं शक्नोति। तस्य तस्य तत्परत्वात् तस्य काव्यस्य तस्य प्रकाशकः खलु कालिदासः। विशुद्धिचक्रे परवाकाशः भवति। तस्मिन् चिदाकाशे प्रकाशवत् चिदाकाशे ज्ञानस्य विमर्शात्मिकाया भगवत्याः प्रकाशकत्वम् और विमर्शेन स्वात्मशम्भोः अपि प्रकाशकत्वात् कालिदासे चन्द्रत्वारोपः। तत्र हलादकत्वात् चन्द्रमसः हलादकत्वम् इति यावत् प्रसिद्धम्। अथ महाकालिकोपासनायाः फलं साक्षात्तागम सिद्धांत प्रदर्शनमुखेन प्रदर्शयितुम् आदौ तदुपासनं वयो सर्वाभीष्टसिद्धये विधत्ते। तो शाक्तागम सिद्धांत प्रदर्शनम् अत्र मुख्यम्। अत्र फलं शक्त्युपासना तत्र भवति त्वदरूपसंवित्तये। श्लोकः वर्तते आरभट्या शशिखंड मंडित जटाजूटन्यकुंडस्रजा। तो भगवत्याः रूपस्य प्रतिपत्त्यर्थमिद आरभट्या तद् भगवत्या यत् रौद्रम् आरभटिं वीररस परः रूपं वर्तते तस्य रूपस्य आराधना फलं भगवत्याः वास्तविकस्य रूपस्य ज्ञानं पारमार्थिक रूपस्य ज्ञानं। ये देवी दुर्धर कृतांत मुखांतरस्था ये काली काल घन पास नितांत बुद्धा ये चंडी चंड गुरुकल मस सिंधु मग्ना स्थान्यासी मोचे सितारे स्मृति। पास जी अत्र तान् पासि मोचयसि तारयसि स्मृतैव। एकैकं कृत्वा तान् पासि दुर्धर्कृतान्तमुखान्तरस्था तेषां रक्षां करोसि। चंडी चंड गुरु कलमश सिद्धमगना मोचयसि आत्मना निगडये। ये देवी दुर्धर कृतांत मुखांतरस्था। ये दुर्धर कृतान्तस्य मृत्योः मुखे स्थिताः तान् मोचयति। तान् पासि रक्षति पासि मोचयसि बन्धनात् मोचयसि और स्मृतैव स्मृति मात्रेण एवं मध्ये कुतस्मात् प्राप्तं दुरितापनयनेन। तो भगवत्याः दुरितापनयनेन तत्र कश्चित् कृष्यचान्द्राय धर्मेण पापम् उपनुदते। श्रुति वर्तते न वा। धर्मानुष्ठानेन पापस्य अपनोदनं भगवत्या न क्रियते। ये स्वधर्मे मतिं विधाय किं वर्तते भवतां पाठे शोभनं ये क्वचित् लिखितं प्राप्तं भवता यदस्ति। जी पंचस्तवी इत्यस्मिन् स्तोत्रे अस्ति स्वामी। तो तान् पासि मोचयसि तारयसि स्मृतैव
अत्यस्य दुरितापनयनेन दुरितानां दुरितानाम् अपनयनं तत्र धर्मानुष्ठानेन न भवति। कथं न भवति? यतोहि धर्मकर्मनिलया तु साक्षात् भगवती एव। यद्धर्मकर्मनिलया प्रवदन्ति तज्ञा यज्ञादिपुण्यमखिलं सकलं भज। तो तत्र धर्मादीनाम् अनुष्ठातृत्वम् अनुष्ठानेन न भवति, किन्तु स्मृतिमात्रेणैव भवति। स्मृतिमात्रेणैव पाप्मना पापानां कर्तृत्वं तेषां दुरितफलम् अपि एक तत्क्षणात् एव नाशयति। दूरीकरोतु इति योजना। चिद्गगनस्य अत्र यद्यपि दूरीकरोति इति आशीर्वर्तते, तथापि चिद्गगनस्य प्रकाशके अस्मिन् ग्रन्थे चिद्गगनस्य चिद्गगनं यथा प्रकाशते बोधगम्यः भवति, तथा अस्मिन् ग्रन्थे चन्द्रिकात्वम् आरोपयितुं कालिदासे चन्द्रत्वारोपः। रोगनं चिद्गगनचन्द्रिकाभ्येः शमयतु संसार दावदवथुं वः। तो महाकालिकोपासनायाः फलं शाक्तागम सिद्धांत प्रदर्शन मुखेन प्रदर्शयितुम् आदौ तदुपासनमेव सर्वाभीष्टसिद्धये विदत्ते। उपासनायां किं भवति? अमुकं विद्महे अमुकं धीमहि और तन्नः प्रचोदयात् इत्येव उपासनायाः अस्मिन्नेव त्रिषु एव कृत्येषु उपासना अंतर्भाव्यते। अमुक देवतां विद्महे देवता स्वरूपं देवतायाः ध्यानादिकं मंत्रादिकं पूजाविधानम् अविदित्वा अभिज्ञाय तत्र उपासना आराधनादौ प्रवृत्ति कथं स्यात्? अतएव विद्महे और स्वरूपं शास्त्रमुखेन गुरुमुखेन निश्चित्य तस्य तत्र ध्यानं क्रियते। धीमहि अविच्छिन्न शैलधारायाः चित्तस्य अविच्छिन्न तैलधारावत् प्रवाहः तत्र भवति। देवता स्वरूपे ध्याने नावसु वा अविच्छिन्न तदनन्तरं धीमहि तदनन्तरं स तादाप्यापन्नः सन् देवतया देवता एव स्वयं साधकं प्रेरयति, स्वस्मिन् नियोजयति। निवसिष्यसि मय्येव अत ऊर्ध्वं न संशयः। मय्येव मनाधत्स्व मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अत ऊर्ध्वं न संशय इत्यस्मिन् सम्पूर्णम् उपासना शास्त्रं सम्पूर्णम् अस्मिन्नेव सम्पूर्णं समाविष्टम्। तदुपासनमेव सर्वाभीष्टसिद्धये विधत्ते। इदानीं चिल्लोचनेन सततं पठ्यतां शिवं मणि भट्टाजी पठिष्यति। तो बॉबी भट्ट प्रणम्यन्ते स्वामीचरण। हाँ जी, गलता वर्तते गीत चिल्लोतं शिवमेकितुं चिल्लोचनेन सततं चिल्लोचनेन सततं शिवमीक्षितुमन्वये च सद्भावं शिवमीक्षितुमन्वये च सद्भावं लब्धुं च पूर्णभावं लब्धुं च पूर्णभावं यदि चेतः यदि चेतः समुपाध्वमिमाम् समुपाद्यमिमाम् इमां नाम चिद्गगनचन्द्रिका ग्रन्थं स्तोत्रं वा समुपाध्व अस्य उपासनां कुर्वन्तु। किमर्थम्? एकस्तु चिल्लोचनेन सततं शिवमीक्षितुम्। चिल्लोचनं किम्? एकस्तु भवति चर्मचक्षुः, येन केवलं घटपटादीनां प्रमेयानां प्रत्यक्षं भवति। अपरः भवति सूक्ष्मचक्षुः। तत्र योगिनां ये अन्यथा ये अतिदूरादिसामीप्यादि दोषेभ्यः ये दृष्टिगोचराः न सन्ति, तेषामपि योगादित्राटकादिद्वारेण यथा द्वादशाक्षर मंत्रस्य अनुष्ठानेन किं पुमान् पश्यति सप्तमे अह्नि पुमान् पश्यति खेचरान् अंतरिक्षचरान् अपि दृष्ट्या दृग्भ्यां तत्र येषां चाक्षुषं प्रत्यक्षं कर्तुं समर्थः भवति उपासकः। तृतीयः भवति शास्त्रदृष्ट्या व्यनजमि।
शास्त्रे यस्य पदार्थस्य यस्य यादृशं स्वरूपं तत् केवलं चक्षुरादिभिः यत् प्रतीतं चक्षुरादिभिः यत् प्रतीयते तत्र पृथुपृथुञाकारः खर्वरद्वयः संयोगेन किं प्रतिभाति ये घटः अयं घटः एवं प्रत्ययः भवति चक्षुषा किन्तु शास्त्रदृष्ट्या किं भवति अंतःकरणावच्छिन्न संवित् शक्तिः ज्ञानशक्तिः अंतःकरणावच्छिन्ना सति तत्र अंतःकरणेन संस्कृता घटादि घटपटादि पदार्थ नाम रूपादि विधौ संस्कृता चक्षुरादि रूपेण बहिर्निर्गत्य घटादीनाम् अज्ञानाकारम् आवरणं भङ्क्त्वा घटेन ऐक्यं प्राप्नोसि ये भवति शास्त्रदृष्ट्या दर्शनम् तर्हि एव दर्शनशास्त्रं मीमांसा पूजित विचारः कथं भवति यदि साधारणजनेभ्यः ये निरक्षरेभ्यः यत् अन्यथा अधिगन्तुं न शक्यते तत् शास्त्रदृष्ट्या एभ्यः प्रतीयते भवति शास्त्रदृष्टिः शास्त्रदृष्ट्या शास्त्रलोचनम् तृतीयं भवति चिद्लोचनम् चिद्लोचनं भवति यत्र योगिनां चित्तशक्तिपातेन गुरुणा चित्शक्तिपातेन यत् दृग्दृश्य ज्ञान ज्ञातृ ज्ञेय इति विभागात् परतरं तर्हि एव सततं शिवं वीक्षितुं मन्ये ये साधारणेभ्यः यदानीं श्रूयते तदानीं दृश्यते न यदानीं रसनयाः रसं भाव्यते तदानीं घ्राणं न भवति यदानीं जिगर्यते तदानीं स्पृश्यते नहि इति मनसः एकैकं सर्वासु इन्द्रियासु मनः युगपत् न प्रयुज्यते इति उपनिषदानाम् उपनिषत् सिद्धान्तः किन्तु चक्षुषा योगिभ्यः चाक्षुषी दीक्षा संपन्नेभ्यः सर्वत्र शिवदृष्टि तस्मात् शब्दार्थ चिंतासु नसावस्था नयाश्व शब्दसु अर्थसु चिंतासु कापि अवस्था ईदृशी नास्ति यत् शिवेन न अधिष्ठिताः ये योगिनः ये प्रत्यभिज्ञा योगिनः विशेषतया येषां सिद्धिं मनोनिग्रहाधीनं न भवति यास्यते चलित्वा यास्यते कुत्र सर्वं शिवमयं जगत् शिवमयं संपूर्णं यत् द्रष्टुम् इच्छति तर्हि किं कुर्यात् चिल्लोचनेन चैतन्य रूप चिद अत्र द्वितीयं सकृत विभातोऽयम् आत्मा एकस्तु सृष्टः द्वितीय तस्य उपनिषत्सु तु तस्य सकृत् दिवा भवति सूर्यास्तं न भवति एक कृत उदितेऽपि चित् शक्तिः चिल्लोचनस्य सकृत् उन्मीलिते सति पुनः तस्य निमेषः न भवति एवं चित्लोचनेन यदि शिवम् ईक्षितुम् इच्छति शिवं द्रष्टुम् इच्छति ईक्षितुं सततं तत्र सातत्यं कदाचित् तु परिम्लुत शिवस्य पुरोवर्ती शिवस्य लिङ्गविग्रहादौ अपि यदि केवलं ध्यानेन ध्यानपूर्वकम् अवलोकयेत् चेत् तर्हि अपि कदाचित् विक्षेपः भवत्येव चक्षुषा इतस्ततः विक्षेपः भवति चञ्चलाः चक्षुषि चाञ्चल्यं समायाति किन्तु यदि सततं शिवं वीक्षितो तर्हि सद्भावम् अन्वये च सद्भावम् अन्वयः घटपटादिषु शिवत्वान्वय अन्वये सद्भावम् सद्भूतः शिवः असद्भूते शिवव्यतिरिक्ते शिवव्यतिरिक्तम् अपि अन्वेति नसावस्था न या शिव अर्थात सर्वासु अवस्थासु शिवान्वयः यदि भवान् ईक्षितुम् इच्छति दृष्टुम् इच्छति लब्धुं च पूर्णभावम् तो यदि शिवे प्रमेये शिवत्व व्याप्तिः प्रमाणे शिवत्व व्याप्तिः प्रमादरि शिवत्व व्याप्तिः तो शिव व्यतिरिक्तं किम् अवशिष्टम् न वेदमस्तत्तत्त्वं वयमेतो यत्त्वं न भवति यद् न भवति तो लब्धुं च पूर्णभावम् पूर्णत्वेन अंतःपूर्णं बहिःपूर्णं पूर्ण कुंभनिवारणवे एवं पूर्णभावं यदि प्राप्तुम् इच्छति यदि चेतः समुपात्तमिमाम् इमां चिद्गगनचन्द्रिका ग्रन्थम् अधीयत तत् ग्रन्थे प्ररोचयितुं ग्रन्थे प्रवृत्तिः केवलं नाममात्रेणैव तु न भवति प्रयोजनम् अनुद्दिश्य नमन्तोऽपि प्रवर्तते
पत्र प्रयोजनं साभिप्राय अत्र केवलम् अस्य किं नाम अस्य येषां ग्रन्थारम्भप्रवृत्तयः अत्र दीयन्ते यतोहि यदि भवताम् ईदृशी इच्छा स्यात् चेत् यदि चिद्लोचनेन शिवस्य सततेन शिवस्य सद्भावम् और अन्वये च प्रपंचे 37 अन्वये वा 37 तत्त्वात्मके प्रपंचे शिवः अन्वितः अनुस्यूतः तस्य सद्भावः तदधीतत्वात् शिवस्य सद्भावः इति भवान् प्रत्यभिज्ञातुम् इच्छति और पूर्णभावम् आत्मनः पूर्णभावम् अर्थात् आत्मनि आत्मनः शिवस्यैव तत्र प्रमात्र प्रमाण प्रमेय ज्ञाता ज्ञान ज्ञेय इत्यादि भेदराहित्यं शिवं स्वात्मा भेदेन व्यपगन्तुं यदि भवताम् इच्छा स्यात् तर्हि चिदगगनचन्द्रिकाम् अधीयतां समुपार्थ। तो अत्र इमां चिदगगनचन्द्रिकां चिदगगनचन्द्रिकाम् अध्याप्यतां तत्र चिदगगनचन्द्रिका इति पदेन चन्द्रिकायाः 16 कलाः भवन्ति। तत्र सादा शैवी कला सादाख्या कला भवति षोडशी कला सप्तदशमी कला भवति षोडशी कला सदाशिवे स्वकलान्ते लीयते सचराचरम्। ये तन्त्रालोक दिशापि यदि षोडशी कलायाः अनन्तरं त्रुटिपातः भवति त्रुटिपातः तान्त्रिकाणाम् यथा योगीनां वृत्तिविसर्जनं भवति तथैव आगमिकानां त्रुटिपातः भवति ततस्त्रुटिशक्त्या त्रुटिपातानन्तरं सदाशिवे स्वकलान्ते लीयते सचराचर तत्र प्रपञ्चस्य अर्थात् चराचर प्रपञ्चस्य शिवे लयः भवति अर्थात् प्रपञ्च अत्र प्रतियोगित्वं तु नास्ति अन्वये च सद्भावम् अन्वये च सद्भावम् इति युक्त्या अन्वये तत्र ये आरोपिताकारं परिणामवत् और ये आरोपितं विच्छन्ति आरोपितं प्रपंचम शिवे आरोपितं शिवं यत् अन्वयव्यतिरेकेण प्रपंचव्यतिरेकी शिवः इति येषां मतं ते अत्र न सत्कृता यतोहि नैकर्षित भक्तिभावं भक्तिभावेन देवीं स्तुन्वन् प्रपंचम प्रपंच प्रपंचावच्छिन्नां भगवतीं कश्चित् तत्र तत्र कश्चित् मानसाङ्कर्यं स्यात् मानसाङ्कर्यं न इच्छति अत एव चेतः समुपाद्धमिमां यदि चिल्लोचनेन स्वप्रकाशानन्द संविद्रूपेण लोचनेन शिववीक्षितुं स्वतादात्म्येन दृष्टुं शिवः परप्रमाता कदानीमपि प्रमेयकूटौ नावतरति शिवः इदङ्कारास्पदत्वं शिवस्य न कदानीमपि सम्भवति प्रमेये तत्र प्रमेयजाते शिवस्य व्याप्तिः तत्र भवति प्रमायाः अधीनं प्रमेयप्रमाणव्यवहारयोः आश्रयः प्रमाता भवति बौद्धेभ्यः अपि स्वीक्रियते प्रमातुः अपरप्रमातुः शिवत्वं केवलं स्वात्माभेदे नैव सम्भवति इदङ्कारास्पदत्वेन न अत्र यदि चिल्लोचन तर्हि चिल्लोचनेन चक्षुषा भगवतः पंचवक्त्रं त्रिनेत्रं ध्यायेत् नित्यं महेशं वज्रगिरिनिभम् इत्यादि रूपस्य मनसा भावयितुं शक्यते मन्दविग्रहलिङ्गविग्रहादिषु भगवतः बुद्धिः निधीयते किन्तु चिल्लोचन शास्त्रदृष्ट्यापि शिव तत्र ईदृशाय नमः तत्र किं भवति रुद्रप्रश्न इत्यादिषु निरूपिताः जाता अवधाना और द्वन्द्वा इति ऋचाभिः इवः यथा निरूपिताः प्रतिपादिताः तादृशं शास्त्रमुखेन अधिगन्तुं शक्यते किन्तु चित्लोचनेन चैतन्य शुद्ध चैत्यवर्ज्य चितिवर्ज्य चैत्यवर्ज्य चिदात्मकेन लोचनेन यत्र चैत्यकलङ्क संकोचः यत्र न भवति तादृशेन तादृश्या चिन्मात्र लोचनेन प्रतीति अत्र लोचनं चाक्षुषलोचनम् अत्र न भवति केवलं प्रतीति मात्रं तेन शुभवीक्षितुं यदि तव इच्छा स्यात् चेत् तर्हि
इमां समुपाद्धं शिवस्य अन्वये सद्भावे च जगतः सद्भावं वीक्षितुम् आत्मनश्च शिवतादात्म्येन वीक्षितस्य जगति पूर्णभावं पूर्णत्वं व्यापकत्वं च लघुत्वं युष्माकं सूत्रीणां चेतो यदि वर्तते तर्हि इमां बुद्धौ सन्निहितां महाकालिकां समुपाद्धं सम्यक् तस्याः उपासनां कुरुत्वमित्यर्थः। कथं क्रियते यथो हि अत्र आगमिकानां पौराणिकानां स्मार्तानां वैदिकानां च मतं अत्र भिन्नम्। वैदिकेषु तु शास्त्रीयेणैव महावाक्येन समूलस्य तस्य निवृत्तेः अविद्यायाः निवृत्तिः महावाक्येनैव भवति, महावाक्येनैव तस्य निवृत्तिर्भवति इति श्रोत्रियाः। पौराणिकानां मते तु भवति शिव पूर्णत्वं केवलम् अस्य जगतः सद्भावः शिवस्य अन्वयः तत्र वर्तते। सर्वं शिवमयं जगत् चलित्वा यास्यति कुत्र सर्वं शिवमयं जगत्। पौराणिकानाम् आगमिकानां मते शिवस्य पूर्णभावं व्यापकत्वं च लब्धुं यदि श्रोत्रीणां चेतो वर्तते तर्हि बुद्धौ सन्निहितायां शिवस्य अविनाभावभूता अनुग्रहात्मिका भगवती कालसंकर्षिणी भगवती यदानीमनुगृह्णाति शिवसद्भावं प्रापयति तदानीम् एव शिवस्य स्वात्माभेदेन अभ्युपगतिः सम्भवति। अतएव अस्य कृते किं क्रियतां देवीं समुपाध्वा सम्यक् तो अत्र दृढोऽपि अर्थः इमां समुपाद्वम् इमां भगवतीं समुपादध्वं यदवा प्रतिपाद्य प्रति तथा विधानाविधेयोः अविनाभावात् ये चिच्चन्द्रिका ग्रन्थ एव चिद्गणचन्द्रिका ग्रन्थ एव भगवत्याः स्वरूपं इत्यविभङ्ग्या सूच्यते। चिद्गणचन्द्रिका ग्रन्थम् उपाध्वम् उपास्यतां चिद्गणचन्द्रिकां परिशील्यतां चिद्गणचन्द्रिकायाः प्रतिपाद्याम् उपास्यतां चिद्गणचन्द्रिकायां यथा प्रतिपादितां तादृशीं भगवतीम् उपास्यताम् इति यस्य बहुविधो अर्थः सम्भवति। सकल शब्दमयी किल तद निखिल मूर्ति सुमे भवदन्वय परस्यात् बहिः इति विचिन्त्य शिवे शमिता शिवे ताशिवे जगत उपार्जन चिंतन वर्जिता न खलु काचन काल चला अस्ति अनया एव रीत्या अस्य शाम्भवोपायत्वेन अस्मिन् एव बहुषु श्लोकेषु शाम्भवोपाय प्राप्यत्वं भगवतः शिवस्य अर्थात स्वप्रकाशात्मनः शिवस्य शाम्भवोपाय प्राप्यत्वम् अत्र निरूपितं वर्तते। सत्य यद्यपि शाक्तोपायपरोऽयं ग्रन्थः शक्तिप्राधान्येन उपायानां निरूपणं वर्तते तथापि शाक्तोपायः अत्र बालः यथा तत्र अकिञ्चित् चिन्तकस्यैव गुरुणा प्रतिबोधतः आवेश उत्पद्यते। अनेन इत्येव चिल्लोचनेन शिवस्य वीक्षणम्। शक्तिवतोर्वेदो शैवे जातु न वर्ण्यते। यदि चिल्लोचनेन तो तत्र परामर्शते अस्य इमाम् इति पदः इमाम् इति पदम् इति स्थाने उमाम् इति पाठो युक्तः। वस्तुतस्तु तत्र बहवः पाठभेदाः। समुपाद्धम् उमा नाम ये तत्र लोकरूढ्या तु उमा तपश्च ये बालिका त्वं बालिका लघीयसी बालिका शिवं वृणीतुं कठिनं तपश्चर्यां मा कुरु इति निवार्यमाणा मातुः निवार्यमाणा सा उमा मागच्छ वनं प्रति मागच्छ बाल्यवयसि इति निवार्यमाणा उमा इति नामधेया आगमिकानां मते उकार प्राधान्येन शक्ति प्रणवः भवति उमा। उकारं वादित तत्र तन्त्रागमेषु उमा इति पदस्य अस्मिन्नपि ग्रन्थे आगमिष्यति। उकारः प्रथमं तदनन्तरं मकारः तदनन्तरम् अकारः अकारमकारयोः मकारानन्तरम् अकारः भवति। अस्य नाम शक्तिप्रणवः।
शक्तिप्रणवः मतान्तरे शक्तिप्रणवः लेखापर्यायः, अत्र तु शक्तिप्रणवः उमा इव भवति, समुपात्तमुमा। उमायाः उमा सतस्मिन्नेव आकाशे श्रियमा जगाम बहुशोभमानामुमा महिमवती। इन्द्रः देवेषु अधिकारदृप्तः इन्द्रः, ये शोभनं विदे इन्द्र अग्नि वरुण वायु इत्यादयः तत्र तिरस्कृताः, यक्षस्य पुरतः तिरस्कृताः, अत्र प्रत्यागताः। इदानीमहं स्वयं गत्वा ज्ञातुम् इच्छामि, स्वयं गत्वा ज्ञास्यामि को अयं यक्षः कः खलु। इन्द्रः गच्छति, स तस्मात् तिरोदधे, स तस्मिन्नेव आकाशे स्त्रियमा जगाम बहु शोभमान उमा हेमवती। सा एव हेमवती उमा ब्रह्मविद्याया अधिष्ठात्री मन्यते। यथा चिदगणचन्द्रिकाया भगवती कालदर्शिनी महाकालिका भगवती अत्र अस्याः प्रतिपाद्या, सा एव अधिष्ठात्री, एवं उपनिषदानाम् अधिष्ठात्री अपि भवति उमा भगवती। ये त्विमाम् उपनिषद ब्रह्म विद्यां स्वात्मा भेदेन अभ्युपगच्छन्तो सन्तः तेषाम् अविद्यादि दोषान् संसार रोगादि दोषान् शातयेति, नितरां शातयति इति उपनिषद उपनिपूर्वकं सदेः एवं अर्थस्य श्रवणात् इति भगवान् भाष्यकारः। तो उपनिषद इति इत्यस्य उपनिषदाम् अधिष्ठात्री देवी उमा एव वर्तते। अतएव उमा इति पदम हैमवती उमा, द्वितीयः भवति उकार मकार और अग्रे अकार इति संयुज्य उमा इति भवति शक्तिप्रणवः। तृतीयः भवति उमा नाम भगवती पार्वती उमा गच्छयति, तत्र बाल्यावस्थायामेव शिवस्य लीलभिषया भगवती वनं गतवती, तदानीं मातुः सर्वेभ्यः परिजनेभ्यः निवार्यमाणा, सा उमा उमा इति मागच्छ इति सर्वेभ्यः निवार्यमाणा उमा इति नामधेया इति नाम्ना प्रसिद्धिम् अवाप। यदि चेतः समुपाढ्यमिमां त्वल्लोचनेन इति क्वचित् पाठः उमा इति वस्तुतस्तु इमाम इत्यस्य स्थाने उमा इति पाठो युक्तः। उपास्य देवतायाः प्राग अनिर्देशेन इदम् आपरामर्शा योगात्, इदम् आपरामर्शा योगात्। त्वल्लोचनेति त्वल्लोचनेन इति क्वचित् पाठः, चिल्लोचनेन त्वल्लोचनेन सततं शुभवीक्षितम्। भवानी अष्टके अपि वर्तते, आनन्दलहर्यां परमशिवदिङ्मात्र विषयः। भगवत्याः स्वरूपं केवलं परमेश्वरस्य दृष्ट्या एव अवलोकयते। भगवती पुनः कीदृशी? सदा परमेश्वराकारे ध्यानस्तिमितलोचना। चिल्लोचनेन, चिल्लोचन इति स्थाने त्वल्लोचन इति पाठः अपि समीचीनं। तत्रापि बहु अपपाठ एव, क्वचित् कः पाठस्तु अपपाठ एव, जगन्मातुः प्रागस्त्रवा संबोध्यत्वेन अनिर्देशात्। तत्र प्रायशः चिल्लोचने पल्लोचनेन सततं, तत्र इदानीमेव सख्यहानिके द्वित्रासु श्लोकासु कश्चित् प्रकरणं भिन्नं वर्तते। तैव द्वितीय एव चतुर्थे एव युष्मत् इति पदस्य प्रयोगः तत्र श्लिष्टः न प्रतीयते। अत एव अनेन अस्य व्याख्यात्रिणा महाभागेन त्वल्लोचनेन इति पाठः न स्वीकृतं। मम मते तु त्वल्लोचनेन इति पाठः अतीव समीचीनः। विमर्शशक्त्या यथा शिवः स्वात्माभेदेन अभ्युपगम्यते, तथैव अन्यान्नपि प्रत्यभिज्ञापयितुं कः अन्यः कः उपास्यः? भगवती एव। त्वल्लोचनेन सततं शिवमीक्षितुं, शिवस्य सातत्यम् उपलब्धिः। यतो हि भगवती दृष्ट्या शिवव्यतिरिक्तं नास्ति किमपि अन्यत्। तस्याहं न प्रणश्यामि, स च मे न प्रणश्यति। यो मां पश्यति सर्वं च मयि पश्यति, तस्याः न प्रणश्यामि, स च मे न। भगवत्याः सातत्यं नित्य
नित्यप्राप्तस्य परमेश्वरस्य सुप्रकाशात्मनः परमेश्वरस्य यथा भगवती सततं स्वात्माभेदेन स्वात्मा भिन्नतया यथा परमेश्वरं जानाति यदि तथैव भवतामपि तदवत् शिवस्य सततं द्रष्टुम् इच्छा स्यात् चेत् सततं शिवस्य प्राप्त्यर्थं यदि भवान् सन्नद्धः तर्हि इमां चलिकां समुपात्यत्वं तत्र अनुबन्धः एषु अनुबन्धः वर्तते द्वित्रासु श्लोकेषु द्वित्रिः श्लोकेषु अनुबन्धः अत्र वर्तते अनुबन्धस्य तु नो चेत् प्रयोजनम् अनुद्दिश्य न कस्यापि केवलं स्तुत्यात्मकं स्तुतिमात्रम् अत्र वर्तते स्तुतिः एव अत्र वर्तते इति कृत्वा तन्न कलौ तर्हि अस्य वैशिष्ट्यं वर्तते यतोहि कलौ मनुष्यप्रणीता स्तुतयः न सफला तो अतएव अस्य भगवत्या सर्वान्ते भगवत्याः स्तवने कथयिष्यति यथा भगवता भाष्यकारेण सौन्दर्यलहर्यान्ते प्रोक्तं त्वदीयाभिर्वाग्भूय तव जननि वाचां स्तुतीयम् एवं महाकविना अपि सर्वान्ते एवमेव प्रतिपादितं यदत्र मम किमपि नास्ति तो यदि चिल्लोचनेन भगवत्या दृष्ट्या यथा शिवः प्रतीयते विद्यात्मकम् आगमदृष्ट्या शिवस्य प्रतिपादनार्थम् तत्र प्रपञ्चे षट्त्रिंशत्तत्त्वात्मके षडध्वात्मके प्रपञ्चे यदि शिवस्य अन्वयः भवान् अधिगन्तुमिच्छति और यदि परमानन्दस्य प्राप्तिम् इच्छति तर्हि भगवतीम् आराध्यतां यदि भगवत्याः अभिधानात्मकम् एनं ग्रन्थम् आसाद्यतां परिशील्यताम् इति इत्यस्य अग्रे श्वः अध्येष्यामः। ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सस्किन् शिवाय परमात्म ओम नमः शिवाय सततं पच्चकृत्य विधायिनि चिदानंद परमात्म